काय मुक्तिवे नम प्राणापानायते रमंद यहायमस्तपुरोषस्सहासो नासोरुजस्य भाके अमृतस्य लोके उदे एनं भगो अग्रभीतुदे एनं सोमो अंशुमान उदे एनं मरुतो देवावृन्द्राग्ने स्वस्तजे इह तेजोरिह प्राण इहायोरिह ते मनाः उत्वा निरुडच्चापादेभ्यो देव्या वाजाभारामसि
उत्कावत पुरुषमावापत्था वृज्जोपड्वी समोमुञ्जमानः माच्छुत्था अस्माल्लोकादग्ने सूर्यस्य सन्दृजाः तद्भ्युम्बातप्पवताम् माधरस्वातभ्युम् वरडन्तमृतान्यापाः सूर्यस्ते तन्वे हेतुन्तापदत्वाम् मृत्युर्दायताम् मा प्रमेष्ठाः उद्यानन्ते पुरुषणावजानम् जीवादन्ते दक्षादातिम् कृणोमि आहिरो हेममृतम् मा ते मनस्तत्रागान् मधुरभून्मा जीवेभ्यो मानोगा पितॄन् विश्वे देवाभिरक्षन्दत्वेहाम् मा गता नामादिधायेनेन्दमरावतम् आरोहतमासो ज्योतिरे च देहस्थौरभामहे यामश्चत्वामा जबलश्च प्रेरितो यमत्तजोपाधिरक्षे स्वानौ अर्वाङ्गे हिमाविदीध्यो मात्रातिष्ठपराङ्मनाः मयिदं बन्धामनोगा भीम एष एन पूर्वन्ने यथा तं ब्रावीमि तमा एतत्पुरुषमाप्रबद्धा भयं परस्तादभायन्ते अर्वाक् रक्षन्दत्वाग्नजोजे अप्सा अन्तारक्षादत्वा मनुष्या आयमिन्धते वैश्वानरो रक्षजातवे एत दिव्यस्त्वामा प्रधाग् विद्युता सहां मात्मा द्रव्यादभिमं स्तारात् सङ्गासुकाच्चरं रक्षादत्वाद्यौ रक्षात् पृथिवी सूर्यश्चत्वा रक्षातां चन्द्रमाश्च अन्तरिक्षं रक्षत देवहेत्याः बोधश्चत्वा प्रतिबोधश्च रक्षतामस्तप्नश्चत्वारमुद्राणश्च रक्षतां गोपायंश्चत्वा जागृविश्च रक्षतां ते त्वा आरक्षन्तु ते त्वा आगोपायन्तु तेभ्योर्मस्तेभ्य स्वाहा जीवेभ्यस्ता समुद्रे वायुरिन्द्रो धातादाधातमेतात्रायामाणः मा त्वा आसीदन्तेनुपयामसि मा त्वा आजम्भस्तम्भाडुर्मातमो विधन्मा जुप्पा परिशुप्रामयुक्तधात्याः उत्त्वा आदित्यावसापो भरन्तो इन्द्राग्निस्वस्तजे इह प्रब्रूहित उत्त्वाद्योरत्रो दिव्युत्प्रजापादिरग्रभीत् उत्त्वा आमृत्योरोषाधे सोमाराग्निरपि भरन् अयन्ते एवा येवास्तयं मामुत्रागाजतः इवं सहस्र मात्वा व्यस्तकेश्योः मात्वा झरुदोरदन् आहाशमवेदं त्वा पुनरागा पुनर्णवः सर्वाङ्गसर्वं तेजकृसर्वमायुष्यदेवदं यावात्ते ज्योतिरभूतवत्तमोऽक्रमेदम् अभत्वं नृत्यं निरुडोदुपयक्षण्यदध्वसि आराभस्त्वे मामृतसंसृष्टिमच्छिद्यमाना जरुदश्चिरस्तुते असन्धाय पुनराभारामृदस्तमोपाका मा प्रमेष्ठाः जीवातां ज्योतिरभ्ये चर्वाङ्गात्वा हरामि शतसारदायाम् अवमञ्जन्मृत्युपासानसन्द्राघीयायुप्रतरन्ते ददामि वातात्ते प्राणमाविदं सूर्याच्चक्षुरहन्तवाम् यत्तेवनस्त्वेदधारयामि संवित्स्वाङ्गैर्वदा जिह्वयालापन्ने यत्तेवनस्त्वेदधारयामि संवित्स्वाङ्गैर्वदा जिह्वयालापन्ने प्राणेन त्वाद्विपदाञ्चतुष्पदामग्निमेव जातमभिसन्धामामि नमस्ते मृत्योचक्षुरे नमः प्राणायादेगरम् अयञ्जीवितमावृतेऽं समीरयामसि कृणाम्यस्य भेषजं मृत्यो मावरोषं मधीः जीवलान्नघर्षाञ्जीवन्ते मोराधीमहं रायमाणां दहामानां दहस्वतीमिह भूमेस्माम् आरिष्टतादये अधिब्रूहि मारामधा सृजेम तवैव संसर्वाः जायहास्तु भवा सर्वमृतं धर्मा यच्छतमपसिद्यादिरिदं दत्तमायोहम् अस्मे मृत्योऽधिब्रूहि मन्दायस्वोदितो कोयमेत् अरिष्टः सर्वाङ्गस्सृज्जरसासितः आयन आत्मना भुजामश्नुतम् देवानां हेति परित्वारुणक्तपारयामि त्वारजासा उत्त्वा मृत्योरापि परम् आराधग्निं क्रव्यादं निरोहं जीवाता वेते परिधिं दधामीं यत्ते येन यानं रसमृत्यो अनवधर्ष्यं पथ इमं तस्माद्दृक्षन्तो ब्रह्मास्मै वर्मा कृण्मसीं यत्ते येन यानं रसमृत्यो अनवधर्ष्यं पथ इमं तस्माद्दक्षन्तो ब्रह्मास्मै वर्मा कृण्मसि कृणोमि ते प्राणापानो जरां मृत्युं दीर्घमायु स्वस्ति वैवस्वतेन प्रहीतान्यमदूतां दरतोपासेथामि दर्वान् अवमञ्जन्मृत्युपास्येष्टे आराधरादन्निरुणोदं परोग्राहिं
सुव्यादप्यसाचान रक्षोयत् सर्वं दुर्भूतं दत्तमा इवापाहन्मसीं यज्ञेम ते नियानम् अग्नेस्ते प्राणमृतादायुष्मदो वन्वे जातवेदः यतो नरिष्या यतो न धनरिष्या अमृतस्तजोस्तत्ते गृणमिदतो तेजमृध्यताम् सिवेते एस्ताम् जव पृथिवी आसन्तापे अभिश्रियौ शिवा भिक्षारिं दत्त्वापो दिव्याप्रियस्तुतिः शिवास्ते दोनाथ उत्तारश्च उत्तारां पृथिवीमभि तत्रत्वायचो रक्षतां सूर्याचन्द्रमसा उभयम् यत्ते वादप्रधानञ्जान्निविङ्ग्रो नोजे त्वं सिवन्ते तन्वे संस्पर्शे सूक्ष्मस्तुते यत्क्षुरेण मर्चयातासु तेजसा वप्ता वपातके तस्मश्रु शुभं मुखं मानाय प्रमोषैः शिवोते एस्ताम्रीः यवा वा बलासा वा दो मधुम् एतो यक्षेते एतो मञ्जतो महादहं यदश्नात् यद्विवादधान्यं कृष्णापयाः यदाद्याह्निदानाद्यं दर्वन्ते अन्नामविङ्ग्रोणामि अह्ने चत्वा रात्राय चोभाभ्यां परिदध्मति हरायेभ्यगभ्यामे परिरक्षतां ततन्ते इदं हायनान्वेगे त्रीणि चत्वारि गृह्मः इन्द्राग्निविश्वे देवास्ते नो मन्यन्त मरुणि यमानाः शरदे त्वा हे मन्दाय वसन्ताय परिषाणदभ्यं शनान् एष वर्धन्त ओषाधीः मृच्चरीजेद्विपदां मृच्चरीशेजुष्पदां तस्मात् त्वां चोर्गोपातेरुद्भारामि समाबिभेः सरिचनमारिषिमारिषिमाभिभेः न वेदत्रामेन्दे नो यन्त्वधमन्तमहं सर्वो वेदत्रा जीवधिगौरस्थपुरोषपशुहं यत्रेदं ब्रह्म क्रियते परिधिर्जीवानायकं परित्वापदसमानेभ्यो विचारात्समन्तुभ्यहम् अमं निर्भवामृतो जीवो माते हा शिशुरसा वत्सरीरं ये मृत्युव एकासं जानास्त्रायधार्याः मुञ्चन्तस्मात् त्वां देवाग्नेर्वै त्वा नरादधि अग्नेश्चरैरमजपारयिष्णोरक्षोहादिदवत्नहम् अथो अभिवजादानं पुतुर्दृढामा भेदजं रक्षोहणं वाजनमाजिघनमित्रं प्रधिष्ठाम् उपाजामि चर्मां सजानो अग्निकृतोभिस्समिद्धस्तमादिनक्तं अयोदंष्टो अर्चिषाया दधानानुपस्पृशजातवेदस्तमित्थः आजपयामो रादेवान्नभस्तक्रव्यादो हृष्ट्वापि धत्स्वासन्नयोदंष्टो अर्चिषाया दधानानुपस्पृशजातवेदस्तमित्थः अयो अदमस्तो अतिथानानुपस्पृशजातवेदस्तमिद्ध आजपयामो रादेवान्नभस्तु कृव्यादो अवृष्ट्वापि धत्स्वासन् उभभाय विन्नपादेयदंस्तो हिंसस्तानोपारं परं च कृतान्तर्क्षेपरीयाग्निजम्भेस्तन्धे चभिया दधानान् अग्ने त्वजं जातधानस्मिन्दि हिंसाधनधानादाहन्त्वेनं परपर्वाण जातवेदसृणे कृव्यान् क्राविष्णुर्विजयनोत्वेनं यत्रेदानीं पश्यासि यत्रेदानीं पश्यान् जातव यत्रेदानीं पश्यान् जातवेदस्तिष्ठन्तमग्न उतवाचरन्तान्तरिक्षे पतन्तं जातधानन्तमस्ता विद्युदर्पदधानः यज्ञेनटो सन्नमामानोऽग्ने वाचासल्यामसनीभिर्जहानः उतारब्धान्तृणेः जातवेद उतारे भाणावृष्टिभिर्जातधानान् अग्ने पूर्वो निजाहिसो जान आमादहकृङ्गातमादन्त्वेनैः यः प्रब्रूहि यः प्रब्रूहि तमस्व अग्नेया दधानो इदं कृणोति तमारापसमिथाय विष्णुचक्षादश्चक्षुषैरन्धयनं तीक्ष्णेन आग्नेयचक्षुषारक्षयज्ञं प्राञ्चमदभ्यप्रणाय प्रचेतः हिंसं रक्षां सविशोचारं मात्वादवन्या दधानादक्षः चक्षारक्षपरिवस्य वीक्षितस्य त्रीणि प्रतिसृणीश्चग्रा प्रतिसृणीश्चग्रा तस्याग्रवृष्टिरहराधारणेः त्रेधा मूलं जातधानस्य वृश्च त्रिजा दधानप्रसीदन्त एतदं अग्ने अनुरोधेन हन्ति समर्चिता स्फूर्जयञ्जातवेदस्समक्षमेण गृणतेन युङ्धि दज्ञे अद्यमेधनजपादो यद्वाचष्टुष्टुं जनेन्दरेभाः मन्योर्मणादस्य रव्याः मन्योर्मणादस्सरव्याः जातया विद्यहृदा ये जातधानान् परा आदृणी तपासा जातधानान् परा आज्ञक्षराजादृणीः पराजरामुरा देवादृणी परा आदृपस्वसो जतशृणीः पराजदेवादोजनम्भृत्यकेरम्भधान्तस्पृष्टाः वाचास्तैर्मुद्रावृच्छन्द्वरुणवृक्षस्येतपृतिधानाः यपौरोरेण क्रविडादमुद्योजस्येन वृषणाय दधानाः यो अघ्नायभराधिक्षेरमज्ञदेनां चेरषाणि हलदाभिरुश्चायम् यः पौरुषेण क्रविडादमुद्योजस्वेन वृषणाय दधानाः यपौरुञ्जाभ्राधिक्षेरमज्ञदेनां चेरषाणि हलदाभिरुश्चां विषङ्गवां दधानाः वृन्तामावृशन्तावदिते द्रेवाः परेणां देवस्तावितपरा भागमोराधीनाञ्जेन्द संवत्सरेण श्रिया यास्तसमादेर्जा दधानो रक्षः
ृत्युञ्जामृत्युञ्जामृत्युञ्जामर्माणि सनादिज्ञमणसंज्ञातधानान्नत्वा रक्षांसि मृता नाशजिज्ञुः सह मोरणोदक्रजातो माते हेत्यामृक्षत दैव्यायाः तन्नो अग्ने अधरादो तन्नो अग्ने अधरादो दक्तस्तुं पश्चात् रक्ष पुरस्तादुपदत्यते अजराजस्तपिष्टाघसं संसो शोचतो दहन्त पश्चात्पुरस्तादराजदोत्राद्गविकाव्येन परिभाष्यज्ञे सखा सखाजमदराजरिम्णेज्ञमर्तो अमर्त्यस्त्वन्नाहं तदज्ञक्षुपदे देहरेभेदा भारतोयेन पश्चादधानानि अथर्वज्योतिरादेव्येन सत्यं धूर्वन्तोजम् हरित्वाग्नेपरं वैमप्रं दास धीमहि विषद्वारणं द्विवेदि वेहं दारं भङ्गुरमादः विषेणाभङ्गुरावाद प्रतिस्म रक्षसो अजहि अग्ने दिग्मेना सजुटादपुरग्राभिरर्चिभिः विद्योतिराभ्रहदाभाजज्ञराभिस्तानगणदेव हित्वा प्रादेवीर्माया चाहते ताभ्यां दुरहार्दा विदादन् प्रादेवीर्माया चाहते दुरेवासिति देशृङ्गे रक्षोऽभ्यो विरक्षे ये देशृङ्गे अजरे जातवेदस्तिग्महे देवब्रह्मा संयुते ताभ्यां दुरहार्दा विदासन्तङ्गिमेदनं प्रच्छञ्चा मर्चिषा जातवेदो विनिक्ष्व अग्निरक्षां सजेदति शुक्रसो चिरमर्चः सुजिपावक ईड्याः इंद्र आज मधपादंडक्षा दुन्यपेतमृषणादमवृधाहवराजनेतमृतोन्योर्मकंदेधानसीजतमुद्रणाः इंद्रा आजमा प्रत्यादिवधिन्द्रोधिव्याघसंसायद्रहाणं द्रौपदी इव जन्मदं परिस्मरेधां तुजेद्भिरेवेन हतं रक्षतो भङ्गुरवादहन्द्रादोमाधुकृतोमाधुकं भोज्यमागदाचिद विदाचादिद्रुहु यो भापाकेर्मणाचरन्तमिष्ट्यानुतेभिर्वचोभिः आपायव काचनासङ्ग्रहभितासन्नस्त्वासादेन्द्रवक्ता ये पागन्तं विहरन्त एवैर्यवा भद्रन्दुरन्दिस्वधाभिः अगः ये वा तान् प्रदातु सोम आवादधातुरुधेरवस्थे य नरसन्दुप्साद विद्वाग्नेयस्वानाङ्गवां दस्तनूनां दुःस्थेनस्ते एकदभ्रे दुःस्थेनस्ते एकदभ्रमे दृढः यतान् तन्वाहतनाज परस्वास्तु तन्वाहतनाजप्रथिवीरथो अस्तु विश्वाह पराश्रितमजदम्बरा सदेवायो माधवादिप्साति नक्तश्च नक्तं श्रीविज्ञानञ्जी कीदृशेजनाय सच्चा सच्चवचासी पस्पृधाते तयोर्यत्सत्यं व्याधरज्जति यस्तदि सोमावति हन्त्या सात् नवाव सोमो जन्महीनोद नक्षत्रियं धियाधारयन्तं हन्त्यरक्षो हन्त्या सद्वदन्तमुभावेन्द्रस्य प्रतिदयाते यदि वाहमनो देवात्मुखं वा देवाप्युषेज्ञेम् किमस्मभ्यं जातवेदर्णे द्रोघवादस्यन्निरुधुं तादन्तम् अद्यामुनि यदि यधानोऽस्मि यदि वायुस्तपुरोरस्याम् अधातवीरेर्विभ्यो याजो मामहं जातु धानेत्याः यो मायातं जातु धानेत्याः यो वाक्षातिरस्मीत्याः इन्द्रस्तं हन्तमहतामधेर्विश्वस्य जन्तोराधमस्पादीष्टं प्रियाजगात् खर्गलेव नक्तमभद्रुस्तन्वाः गुहमन अवरमाणमसापादीष्टग्रावाणभ्यन्तरक्षसाम् उपाब्दैः ये विहरन् विदिष्टध्वमरुतो विक्ष्वीच्छिदां गर्भायतारकसम्पीनष्टनां वजये भूत्वा वदेन्द्रनक्तभर्ये वारिपोधरे देवे अध्वरे निम्रवते दिवोत्मानमिन्द्र सोमादम्बकवंसंसि साधि प्राक्तो अपाक्तो अधरादुदुक्तो हविजाहि रक्षसपर्वादेन एतवत्येपादयन्दिस्वयादव इन्द्रं दिप्सन्द दिप्सवोदाभ्यं ग्रपजोनेभ्यो वदन्नोनंशनं जातमद्भ्याः इन्द्रो यातो नामा भवत्पराधरोः विर्मधीनामभ्याः विवा
अभीदु चक्रपाण सूर्यधावनं पात्रे एव भिन्दन् सतयेतु रक्षसाः सुलोकयातं सुलोकायातं गृहीष्वयात् मुदकोकायातं सुपर्णयात् मुदगृध्रायातं सुपर्णयात् मुदगृध्रायातं दृशन् सुपर्णयातं मुदगृध्रायातं दृशते वप्रमृण्ढ रक्षा इन्द्र मानो रक्ष अभिनज्ञातमावदपोच्छन्त मिथुना एके मिथुनाः पृथिवीन पार्थिवात्मात्मा सौन्दरक्षन् विजयात्मात्मस्मान् इन्द्रा जिहिपुमाञ्जातधानामदस्त्रियं मायासाधारां उग्रीवा सोमोरा देवान्तमा देद्रुसं सूर्यामुच्चरन्तं प्रदे चक्षु चक्षुवेन्द्रस्य सामजागृतं रक्षाभ्यो वधमस्य मसनं जातुमद्भ्याः अयं प्राते सरो मणिः सन्त्वा सञ्जामि यजसा प्रजामायुर्धनञ्च बृहस्पति प्रसूतो यजमान इह मार्षत् आज्यमसि सत्यमसि सत्यस्याध्यक्षमसि हविरसि वैश्वानरं वैश्वदेवमुत्पोतसुष्मकं सत्योजासहोऽसि सहमानमसि सहस्वाराति सहस्वाराति यतस्सहस्वपृतनाः सहस्वपृतन्यतः सहस्रवीर्यमसि तम्मा जन्वाज्यस्याज्यमसि सत्यस्य सत्यमसि सत्यायुरसि सत्यमसुष्मसि सत्येन त्वाभिघारयामि तस्य ते भक्षीय पञ्चानां द्वावातानां यन्त्राय धर्त्राय गृह्णामि पञ्चानां द्वर्तोनां यन्त्राय धर्त्राय गृह्णामि पञ्चानां द्वादिशां यन्त्राय धर्त्राय गृह्णामि पञ्चानां द्वापञ्चजनानां यन्त्राय धर्त्राय गृह्णामि चरोस्त्वापञ्चबिलस्य यन्त्राय धर्त्राय गृह्णामि ब्रह्मणस्त्वा तेजसे यन्त्राय धर्त्राय गृह्णामि क्षत्रस्य तोजसे यन्त्राय धर्त्राय गृह्णामि विषयत्वा यन्त्राय धर्त्राय गृह्णामि सुवीर्यायत्वा गृह्णामि सुप्रजास्त्वायत्वा गृह्णामि रायस्पोषायत्वा गृह्णामि ब्रह्मवर्चसायत्वा गृह्णामि भोरस्माकं हविर्देवानामाशिषो यजमानस्य देवानान्त्वा देवताभ्यो गृह्णामि कामायत्वा गृह्णामि ध्रुवासि ध्रुवाहकं स जातेषु भोजा सन्धेरश्चेत्तावसविदुग्रोऽस्युग्रोऽहं स जातेषु भोजा समुग्रश्चेत्तावसविदभिभोरस्य विभोरहकं स जातेषु भोजासम् अभिभोश्चेत्तावसविद्युनज्मित्वा ब्रह्मणा दैव्येन हव्यायास्मै वोढवे जातवेदाः इन्धानास्त्वा सुप्रजसस्वीराज्योग्जीवेम बलिहृत वयन्ते यन्मे अग्ने अस्येऽज्ञस्यरिष्याद्यद्वा स्कन्दादाज्यस्योत विष्णो तेन हन्मि सपत्नं दुर्मरायुमैनं दधामि निरृत्या उपस्थे भोर्भुवस्वरुच्छुष्म अग्ने यजमानायै धिनुषुष्म अभिदासते अग्ने देवे धमन्विद्धमन्द्रजिह्वामर्त्यस्य ते होदन्मूर्धन्नाजिघन्मिराय स्फोटाय सुप्रजास्त्वाय सुवीर्याय मनोऽसि प्राजापत्यं मनसा मा भूतेनाविषा पाकस्येन्द्रियसवत्नक्षयनी वाचा मे एन्द्रियेणाविषा वसन्तमृतूनां प्रीणामि समाप्रीतप्रीणातु ग्रीष्ममृतूनां प्रीणामि समाप्रीतप्रीणातु वर्षा ऋतूनां प्रीणामि तामाप्रीता प्रीणन्तु शरदमृतूनां प्रीणामि समाप्रीता प्रीणातु हेमन्तशिशिरामृतूनां प्रीणामि तौ मा आप्रीतौ प्रीणीतामग्निशोमयोरहन्देव यज्जया चक्षुष्मान् भूयासमग्नेरहन्देव यज्जया आन्नादो भूयासं दब्धिरस्य दब्धो भूयासमन्दभेयमग्निशोमयोरहन्देव यज्जया वृत्रहा भूयासमिन्द्राग्नियोरहं देवयज्जयेन्द्रियाव्यन्नादो भूयासमिन्द्रस्याहन्देव यज्जयेन्द्रियाविभूयासं महेन्द्रस्याहम् देवयज्जया जयमानं महिमानङ्गमेयमग्ने स्विट्टकृतोऽहं देवयज्जयायुष्मान् यज्ञेन प्रतिष्ठाङ्गमेयम् अग्निर्माधुरिष्टात् पातु सविता घसकं साध्यो मेऽन्ति दूरेरातीयदिदमेतेन जेषं सुरोपवर्षवर्णये हीमान् भद्रान् दुर्जागम् अभ्येहि मा मनोव्रतान्योशीर्षाणि मृढ्वमिडये ह्यदितये हि सरस्वत्ये हिरन्धिरसि रमतिरसि सौनर्यसि जुष्टे जुष्टिन्ते सीयोपहूतौ बहवम्
तेसी यसा मे सत्यासी रस्येज्ञस्य भूयादरेण तामनसा दच्छके यज्ञो दिवकं रोहतु यज्ञो दिवं गच्छतु यो देवयानः पन्थास्तेन यज्ञो देवागमप्ये त्वस्मास्मिन्द्र इन्द्रियं दधा त्वस्मान् राय उत यज्ञास्त चन्दाम् अस्मासु सन्त्वासि शस्तान प्रिया सुप्रदो ओर्तिर्मघो निजुष्टिरसि जुषस्वनो जुष्टानोऽसि जुष्टिन्देगमे यम्मनो ज्योतिर्जुषतामाज्यं विच्छिन्नयज्ञकं समिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा ह्यमादयन्ताम् ब्रह्मभिन्वस्वतो मेमाक्षायिगुर्वतो मेमोपदसत्प्रजापतेर्भागो स्योर्जस्वान् वयस्वान् प्राणापानो मे पाहि समानव्यानो मे पाह्युदानव्यानो मे पाह्यक्षितो पाह्यक्षितोऽस्यक्षिति त्वामामेक्षेष्ठामुत्रामस्मिन् लोके बर्हि सोऽहं देवयज्ञया आप्रजावान् भूयासन्नराशकंसस्याहं देवयज्ञया वसुमान् भूयासमग्ने स्विट्टकृतोऽहं देवयज्ञयायुष्मान् यज्ञेन प्रतिष्ठाङ्गमेयमग्नेरहमुज्जितिमनोज्येषकं सोमस्याहमुज्जितिमनोज्येषमग्नेरहमुज्जितिमनोज्येषम् अग्निशोमयोरहमुज्जितिमनोज्येषमिन्द्राग्नियोरहमुज्जितिमनोज्येषमिन्द्रस्याहमुज्जितिमनोज्येषमिन्द्रस्याहमुज्जितिमनोज्येषम् महेन्द्रस्याहमुज्जितिमनोज्येषम् अग्नेस्विष्टकृतोऽहमुज्जितिमनोज्येषम् वाजस्य मा प्रसवेनो उद्ग्राभेणोदग्रभीत् अथा सपत्नाकम् इन्द्रो वे निग्राभेणाधराकुमकः उद्ग्राभञ्च निग्राभञ्च ब्रह्मदेवाभिवृधन् तथा सपत्तानिन्द्राग्निमे विशोचिनान्व्यस्यताम् एमाग्मन्नाशिशोदोह कामा इन्द्रवन्तो वनामहे धुक्षीमहि प्रजामिषम् रोहितेन त्वाग्निर्देवताङ्गमयतो हरिभ्यां त्वेन्द्रो देवताङ्गमयत्वेतसेन त्वा सूर्यो देवताङ्गमयतु कृते मुञ्चामि रसनामिरस्मिन् वियोग्राजानि परिजत्तनानि धत्तादस्मासुद्रविणञ्यच्च भद्रम् प्रणोद्रूताद्भागदान् देवतासु विष्णोऽसंयोरहं देवयज्ञया यज्ञेन प्रतिष्ठाङ्गमेयकं सोमस्याहं देवयज्ञया सुरेतारेतोऽधिशीया त्वष्टुरहं देवयज्ञया वसूनागं रूपं पुषेयं देवानां पत्नीरग्निर्गृहपतिः यज्ञस्य मिथुनन्दयोरहं देवयज्ञया मिथुनेन प्रभूयासम् वेदोऽसि वित्तिरसि विधेयकर्मासि करुणमसि क्रियासकं सनिरसि सनितासि सनेयं घृतवन्तं कुलायिनकं रायस्पोषकं सहस्रिणं वेदो ददातु वाचिनम् आप्यायतां ध्रुवाघृतेन यज्ञयज्ञं प्रतिदेवयद्भ्यः सूर्याय ऊधोदित्या उपस्थ उरुधारा पृथिवी यज्ञे अस्मिन् प्रजापतेर्विभान्नाम लोकस्तस्मिग्स्त्वा ददामि सहेजमानेन सदसि सन्मे भूयाः सर्वमसि सर्वं मे भूयाः पूर्णमसि पूर्णं मे भूया अक्षितमसि वामे क्षेष्ठा प्राच्यान् दिशि देवा ऋत्विजो मार्जयन्तां दक्षिणायां दिशि मासा पितरो मार्जयन्तां प्रतीच्यान् दिशि गृहा पशवो मार्जयन्तामुदीच्याम् दिश्या भवोषधयो वनस्पतयो मार्जयन्ता मूर्ध्वायां दिशि यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तां विष्णोः क्रमोऽस्यभिमातिः गायत्रेण छन्दसा पृथिवीमनुविक्रमे निर्भक्तस्तयन् विष्णो विष्णो क्रमोऽस्यभिषस्तिः त्रैष्टुभेन छन्दसान्तरिक्षमनुविक्रमे निर्भक्तस्तयन् विष्मः वैष्णोः क्रमोऽसिरादीयतो हन्ता जागतेन छन्दसा देवमनुविक्रमे निर्भक्तस्वयं विष्मो विष्णो क्रमोऽसि शत्रो यतो हन्तानुष्टुभेन छन्दसा दिशोऽनुविक्रमे निर्भक्तस्वयं विष्मः अगन्मसु वस्तुवरगन्मसन्दृशस्ते मा छित्स्रियते तपस्तस्मै ते मा वृक्षि सुभूरसि श्रेष्ठोरश्मि नामा युद्धास्यायुर्मे धेहि वर्चोधासि वर्चो मयि धेहि दमः ममं भ्रातृव्यमाभ्यो दिग्भ्योऽस्यै दिवोऽस्मादन्तरिक्षात्
अस्ति पृथिव्या अस्मादन्नाद्यान्निर्भजामि निर्भक्तस्तयं धृष्णः सञ्ज्योतिषा भुवमैन्द्रियमामृतमन्वावर्ते समहं रजया सम्मया आप्रजा समहकं रायस्पोषेण सम्मया रायस्पोषस्समिद्धो अग्ने मे दीदिः समेद्धा ते अग्ने दीद्या संवसमान यज्ञ वसीयान् भूया समग्न आयुगं शिपावास आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुना अग्ने पवस्वस्वपा अस्मे वर्चस्वीर्यम् दधत्कोशकं रयिं मयि अग्ने गृहपते सुगृहपतिरहन्द्वया गृहपतिना भूयासकं सुगृहपतिर्मया त्वं गृहपतिना भूया शतकं हिमास्तमासि शमासासे तन्दवे ज्योतिष्मदीन्दमासि शमासासे मुष्मै ज्योतिष्मदीम् तामास शमासासे मुष्मै ज्योतिष्मदीम् कस्त्वायनक्ति सत्त्वा विमुञ्चत्वग्ने व्रतपते प्रथमचारिषाम् यज्ञमभूवस आबभूवस प्रजज्ञे सभावृधे प्रदश गन्तन्मे राधि यज्ञमभूव स आबभूवस प्रजज्ञे सभावृधे स देवानामधिपतिर्बभूवसो अस्माकमधिपतिं करोतु वयज्ञस्यामवतयोरयीणाम् गोमागम अग्नेमागम अश्वी यज्ञो नर्वत्सखा सदमिद प्रमृश्य इडावागम येषो असुर प्रजावान् दीर्घो रयि पृथुबुध्न सभावान् यथा वै समृत सोमा एवं वा एते समृत यज्ञा यद्दर सपूर्णमासौ कस्य वाह देवा यज्ञमागच्छन्ति कस्य वा न बहूना यजमानानां यो वै देवता पूर्व परिगृह्णाति सेना स्वभूते यजते तद्वै देवानामायतनयदाहवनीयोऽन्तराग्निवसूनां गार्हपत्यो मनुष्याणामन्वाहार्यवचनपितृणामग्निं गृह्णाति स्व एवायतने देवताः परि गृह्णातिता स्वभूते यजते व्रतेन वै मेध्योऽग्निर्व्रतपदे ब्राह्मणो व्रतभर्तृतमुपैष्यन्नो यात् अग्ने व्रतपदे व्रतञ्चरिष्यामि अग्निर्वै देवानां व्रतपदिस्तस्मा एव प्रतिप्रोच्य व्रतमालभते बर्हिषा पूर्णमासे व्रतमुपैति वत्सैरमावास्यायामेतद्धेतयोरायतनम् उपस्थीर्यपूर्वश्चाग्निरपरश्चेत्याहुर्मनुष्याः श्रेजो वसीय आयत्सम्भूतं भूतम् चित्रकेतुः प्रभानाभान् शुम्भान् ज्योतिष्माघस्तेजस्वानाथवग्रस्तपन्नभितपन्न अचनो रोचमानशोभनशोभमान कल्याणाः మదిదోచిన శ్రీనివాసుడు పద్మావతి మదిదోచిన శ్రీనివాసుడు భక్తావన దీక్షారత చిద్విలాసుడు చిద్విలాసుడు శ్రీనివాస మనోరాజ్య నాయికయగు పద్మ
ज्ञान भक्ति भरित सुगुण वरमणि गण सद्मा श्रीनिवास मनोराज्य नायिक यगु पद्मा ज्ञान भक्ति भरित सुगुण वरमणि गण सद्मा वरमणि गण सद्मा పద్మావతి మది దోచిన శ్రీనివాసుడు పద్మావతి మది దోచిన శ్రీనివాసుడు శుభకరము ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము ఈ ఇరువురి దాంపత్యము విశ్వానికి శుభకరము ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము భక్తాళికి హితకరము పద్మావతి మది దోచిన శ్రీనివాసుడు పద్మావతి మది దోచిన శ్రీనివాసుడు వేదవతి దాల్చిన మహదవతారం శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం శీలవతి వేదవతి దాల్చిన మహదవతారం శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం శ్రీనివాస గళహారం పద్మావతి మది దోచిన శ్రీనివాసుడు పద్మావతి మది దోచిన శ్రీనివాసుడు Bye.
उपस्थेर्नमिच्छन्ति किमु देवायेषान्नवावसानं वास्मिंशो यक्षिमाने देवता वसन्ति एवं विद्वानग्निमुपस्तृणाति यजमानेन ग्राम्याश्च बसवो वरुध्य आरण्याश्चेत्याहृयद्ग्राम्यानुपवसति तेन ग्राम्यानवरुन्धेदारण्यस्याश्नाति तेनारण्यान् यदनाश्वानुपवसेद्विदृतेभ्यस्यादारण्यस्याश्नातीन्द्रियं वा आरण्यमिन्द्रियमेवात्मन्धत्ते यदनाश्वानुपवसेत् क्षोधकस्याद् यदश्नीयात् रुद्रोऽस्य पशो नभिमन्येतापोऽश्नाति तन्नेवासि तन्नेवानसितं न क्षोधको भवति नास्य रुद्रः पशो नभिमन्यते वज्रो वै यज्ञः क्षुत्खलो वै मनुष्यस्य भ्रातृव्यो यदनाश्वानुपवसति वज्रेणैव साक्षात् क्षुधं भ्रातृव्यगं हन्ति यो वै श्रद्धामनारभ्य यज्ञेन यजते न स्येष्टाय श्रद्दधते प्रणयति श्रद्धा वा आवह श्रद्धामेवारभ्य यज्ञेन यजत उभयेस्य देवमनुष्या इष्टाय श्रद्दधते तदाहुरति वा एतावत्प्रन्नेदन्त्यति वा चम्मनो वा वैतानाति नेदन्तीति मनसा प्रणयति यं वै मनो नैवैना प्रणयति अस्कन्न हविर्भवति य एवं वेदयज्ञायुधानि संहरति यज्ञो वै यज्ञायुधानि यज्ञमेव तत्संहरति यदेकमेककं संहरेत् पितृदेवत्यानिश्चर्यत्सह सर्वाणि मानुषाणि द्वे द्वे संभरति याज्यानुवाक्ययोरेव रूपं करोत्यथो मिथुनमेव यो वैदसा यज्ञायुधानि वेदमुखतोऽस्य यज्ञः कल्पते स्भ्यः यो दीक्षामतिरेचयति सप्त अहं प्रचलन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विष्णवे वासुदेवाय धीमहि तन्ना विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्ना लक्ष्मी प्रचोदयात् स्वाहा తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు
నెరబిరుదు మగని కంటే